श्रीगणेशाय नमः। श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल शत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहं रिद्धिमत् यद्वा अयं मन्त्रकृद्वो भगवानखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं। राजोवाच कुत्र क्षक्तुर्भगवता मैत्रेयेणास संगमः कदा वा सह संवाद एतद्वर्णयनः प्रभो न यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसी प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एव मृषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राज्ञा स्वसुतान् साधून् उष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रविश्य लाक्षाभवने ददाह। यदा सभायां कुरुदेवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृपः स्नुषायाः स्वाश्रयहरन्त्यः कुचकुङ्कुमानि। द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचतोदात्समयेन दायं तमोजुषाणो यदजातशत्रोः। यदा च पार्थः प्रहितः सभायां जगद्गुरुर्यानि जगादकृष्णः न तानि पुंसाममृतायनानि राजोरुमेने शतपुण्यलेशः। यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अताह तन्मन्त्रदिशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायं तितिक्षतो दुर्विषहं तवागः सहानुजो यत्र वृकोदराहिः श्वसन् रुषा यत्त्वमलं बिभेषि। पार्थास्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेषनिर्देवदेवः स एष दोषः पुरुषद्वीडास्ते गृहान् प्रविष्टो यमपत्यमत्या उष्णास्य कृष्णाद्विमुखो गतश्रीस्त्यजाश्वशैवं कुलकौशलाय इत्यूचिवास्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतः स्वत्प्रिहणीयशीलः क्षत्तासकर्णानुजसौबलेन क एनमत्रोपजुहावजिह्वं दास्याः सुतं यद्वलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यतामाशु पुराच्छवसानः स इत्थमत्युल्बणकर्णबाणैर्भ्रातुः पुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथो यादुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाव्वयातीर्थपदपदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जे श्वपङ्कतो येषु सरित्सरःसु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः गां पर्यटन्मेध्यविविक्तवृत्तिः सदा प्लुतोऽधः शयनोऽवधूतः अलक्षितः स्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद्गतवान् प्रभासं तावच्छशास क्षितिमेकचक्रा मेकातपत्रामजितेन पार्थः तत्राथ शुश्रावसुरद्विनष्टिं वनं यथा वेणुजवह्निसंश्रयं संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीम् तस्यां तृतस्योशनसो मनोश्च पृथोरथाग्निरसितस्य वायोः तीर्थं सुदासस्य गवां गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्मुखाङ्कितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्त्वतिव्रजसुराष्ट्रमृद्धं सौवीरमत्स्यान् कुरुजाङ्घलांश्च कालेन तावद्यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राक्तनयं प्रतीतम् आलिङ्ग्यगाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानां कच्चित्पुराणो पुरुषौ स्वनाभ्य पाद्मानुवृत्तेः किलावतीर्णौ आसाद उर्व्याः कुशलं विधाय कृताक्षणौ कुशलं शूरगेः कच्चित्कुरूणां परमः सुरिह्नो भामः स आस्ते सुखमङ्गशौरिः यो वै स्वश्रीणां पितृवद्दधाति वरान् वदान्यो वरतर्पणेन कच्चिद्वरूथाधिपतिर्यदूनां
प्रद्युम्न आस्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखं सात्वतवृष्णिभोज दार्शाहकाणामधिपः स आस्ते यमभ्यषिञ्चच्छतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरेः सौम्यसुतसदृक्ष आस्ते गृणीरथिनां साधुसाम्बः असूययं जाम्बवती व्रताढ्या देवं गुहां योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चिद्युयुधान आस्ते यः फाल्गुनाल्लब्धधनुरहस्यः लेभिञ्जसाधु क्षजसेवयैव गतिं तदीयां यतिभिर्दुरापाम् कच्चिद्बुधः स्वस्त्यनमीव आस्ते स्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसुस् वचेष्टता प्रेम विभिन्नधैर्यः कच्चिच्छिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः यो वै स्वगर्भेण दधार देवं त्रयी यथा यज्ञवितारणमर्थम् अपस्विदास्ते भगवान् सुखं वो यः सात्वतां कामदुघो निरुद्धः यमामनन्ति स्मः शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम् अपि स्विदन्ये च निजात्मदैव मनन्यवृत्त्या समनुव्रताये रदीकसत्यात्मजचारुदेष्ण गदादयः स्वस्ति चरन्ति सौम्य अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनो तप्यत यत्सभायां साम्राज्यलक्ष्मा विजयानुवृत्त्या किं वा कृताघेष्वघमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपादं रणभूर्णसेः मार्गं गदायाश्चरतो विचित्रम् कच्चिद्यशोधारथयूथपानां गाण्डीवधन्वो परतारिरास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोष यमावुतस्वित्तनयौ प्रथायः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृथे स्वरिक्थं परात् सुपर्णाविव वज्रिवक्त्रात् अहो पृथापि ध्रियतेर्भकार्थे राजर्षिवर्येण विनापि तेन यत्स्वेकवीरोऽधिरतो विजिज्ञे धनुर्द्वितीयः ककुभश्चतस्रः सौम्यानुशोचे तमदः पतन्तं भ्रात्रे परेताय विदुद्रुहे यः निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्यः पदवीं प्रसादात् चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिमदोत्पथानां महीं मुहुश्चालयतां च मोभिः वधात् प्रपन्नार्ति जिहीर्षयेषोऽप्युपेक्षताघं भगवान् गुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यथा कोर्हति देहयोगं पुरोगुणानामुत कर्मतन्त्रम् तस्य प्रपन्नाखिललोकपानामवस्थितानामनुशासने स्वे अर्थाय जातस्य दुष्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।